मम नाम अच्युत कृष्णः। अहम् आद्या राघवेन्द्र गुरु सार्वभौम कृत दशावतार स्थवनं वदामि। वेद सिद्धमणुतोप्यनुभावं मोददायि महतोपि महत्त्वं बिभ्रतं प्रथयितुं मनवे त्वामीनतां शरणयामि भवन्तं। वेद विप्लुति कृतं विधि जाड्यं हन्त हन्तु मददाज्जलजन्मा। मीन भावन भरेण ततो मे विस्तृणीहि विमलं प्रतिबोधम्। आत्मनैव कमठेन वितन्वन्मन्दरेण च भवा नरणी द्वे। मन्थतो कृतहलाहलवह्निं होतमीन्द्र विपुरुन्दहवींषि। आदिशूकरधरोद्धरणन्ते सिन्धुबन्धुजठरात् श्रुतिगीतम्। मादृशां भवभयो निगतानां रक्षणे परिचयं तदा वै महा। पूर्णचन्द्रगतलक्षणरेखालक्षिता यदि तदैककलायां संश्रितेन्दुमणिदं श्रधरं स्यात् सोपमा भवति सूकररूपा। तावकं नरहरेति विरुद्धं वेषधारणमिदं तनुते नः। अत्यसङ्घटितकर्म च कृत्वा प्रापालये प्रणतमित्युपदेशम्। दारितोदर हिरण्यकशत्रो आन्त्रमाय कलितं तव रूपम्। नारसिंहकलयेननुभूतं शारदं जलधरं सहशम्पं। जानतां निजमनः परमाणौ मातुमेव बलिनिग्रहदम्भात्। वामनं यदभवत्तव रूपं तत्सुखेन भगवन् हृदि कुर्मः। चन्द्रमा इव भुवो रचयन्नक्षत्रयोदमपि यत्त्वमलासीत्। तेन शास्त्रवयशो भुजराजी मुद्रणं तव कृतिं बहुमन्ये। तारणे दुरितनीरनिधेर्न सेतुभावमचिरेणय्यासोः। भासते तव विभोः करुणायाः पूर्वरङ्ग इव दक्षिणसेतोः। त्वं कुचेलमुनिमीषकुचेलात् अर्पणेन कृतवान् कुचेलं। सोऽभवत्तदपि चारुकुचेलालङ्कृतस्तदितवद्भुतमासीत्। सर्वदेवरथचेष्टनमङ्गीकुर्वतस्तव सदैव जगत्याम्। अर्जुनैकरथसारथिभावो विस्मयाय निदृशां न कथञ्चित्। एवमादिविविधैरवतारैः प्राणिता किल जनौघममाघं। सन्निरस्य कमलास्य नमस्यां श्रीकुरुष्व रघुवंशवतंसाम्। इति श्रीराघवेन्द्र इति कृतं दशावतारस्तवनं सम्पूर्णं श्रीकृष्णार्पणमस्तु।